अथ श्रीदुर्गा सप्तश्लोकी शिव उवाच देवी त्वं भक्तसुलभे सर्वकार्यविधायिनी कलौ हि कार्यसिद्ध्यर्थमुपायं ब्रूहि यत्नतः देव्युवाच शृणुदेव प्रवक्ष्यामि कलौ सर्वेष्टसाधनम् मया तवैव स्नेहेनाप्यम्बा स्तुतिः प्रकाश्यते ओम् अस्य श्री दुर्गासप्तश्लोकी स्तोत्रमहामन्त्रस्य नारायण ऋषिः अनुष्टुब् छन्दः श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवताः श्री प्रीत्यर्थे पाठे विनियोगः ज्ञानि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्थैः स्मृता मतिमतीव शुभान् ददासी दारिद्र्य कात्वदन्या सर्वोपकारकरणाय सदार्द चित्ता सर्व शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते शरणागत दीनार्थ परायणे सर्वस्यार्थि हरे देवि नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्य हिनो देवि दुर्गे देवि नमोस्तु ते रोगान तुष्टा रुष्टा तु कामान् माश्रितानाम् न विपन्नराणाम् त्वामाश्रिता ह्याश्रयताम् प्रयान्ति सर्वा बाधा प्रशमनम् त्रैलोक्य एवमेव त्वया कार्यमस्मद्वैरि विनाशनम् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्थै स्मृता मतिमतीव शुभान् दारिद्र्य दुःखभयहारिणि का सर्वोपकार करणाय सर्व मङ्गल शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते शरणागत दीनार्थ परित्राणपरायणे सर्वस्यार्थि हरे देवि नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भये भजस्राहि नो देवि दुर्गे देवि नमोऽस्तु ते रोगा तुष्टा रुष्टा तु कामान् सकला न भीष्टान् त्वामाश्रितानाम् न विपन्नराणाम् त्वामाश्रिता ह्याश्रयताम् प्रयान्ति सर्वा बाधा प्रशमनम् एवमेव त्वया कार्यमस्मद्वैरि विनाशनम् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्मृता मतिमतीव शुभान् ददासि दारिद्र्य दुःखभयहारिणि कात्वदन्या सर्वोपकार करणाय सदार्द सर्व शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते शरणागत दीनार्त सर्वस्यार्ति हरे देवि नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भये सहस्राहिनो देवि दुर्गे देवि नमोऽस्तु ते रोगान शेषा नपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् माश्रितानाम् न विपन्नराणाम् त्वामाश्रिता ह्याश्रयताम् प्रयान्ति सर्वा बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्थैः स्मृता मतिमतीव शुभान् दारिद्र्य दुःखभय हारिणि का सर्वोपकार करणाय सदार्द चित्ता सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते शरणागत दीनार्थ परित्राणपरायणे सर्वस्यार्थि हरे देवि नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भये भजस्राहि नो देवि दुर्गे देवि नमोऽस्तु ते रोगा न शेषा नपहंसि तुष्टा रुष्टा तु कामान् सकला भीष्टान् त्वामाश्रितानाम् न विपन्नराणाम् त्वामाश्रिता ह्याश्रयताम् प्रयान्ति सर्वा बाधा प्रशमनम् त्रैलोक्य एवमेव त्वया कार्यमस्मद्वैरि विनाशनम् ज्ञानिनामपि चेतांसि देवी हिसा सा बलादाकृष्य मोहाय महामाया प्रयच्छति दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्थैः स्मृता मतिमतीव शुभान् ददासि दारिद्र्य दुःखभयहारिणि कात्वदन्या सर्वोपकार करणाय सदार्द चित्ता शिवे शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते शरणागत सर्वस्यार्ति हरे देवि नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भये धाहिनो देवि दुर्गे देवि नमोऽस्तु ते रोगान शेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानाम् न विपन्नराणाम् त्वामाश्रिता ह्याश्रयताम् प्रयान्ति सर्वा बाधा प्रशमनम् त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरि ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्थैः स्मृता मतिमतीव शुभान् दारिद्र्य दुःख भयहारिणि का सर्वोपकार करणाय सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते शरणागत दीनार्त परित्राणपरायणे सर्वस्यार्ति हरे देवि नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भये भजस्राहि देवि दुर्गे देवि नमोऽस्तु ते रोगान शेषा नपहंसि तुष्टा रुष्टा तु कामान् सकला न भीष्टान् त्वामाश्रितानाम् न विपन्नराणाम् त्वामाश्रिता ह्याश्रयताम् प्रयान्ति सर्वा बाधा प्रशमनम् अखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरि विनाशनम् चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति दुर्गे स्मृता हरसि भीतिमशेष स्वस्थै स्मृता मतिमतीव ददासि दारिद्र्यदुःखभयहारिणि कात्वदन्य